ॐ शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ओम नमो भगवते ॐ नमो भगवते वासुदेवाय। तदेव अस्ति वैवस्वताय। ओ आहा ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। मन्त्रद्वयस्य एतत् समाप्तं किल? अस्तु, अन्तिममन्त्रस्य भाष्यमेकवारम्। यः कश्चित् इमं ग्रन्थं ततः यः कश्चित् इमं ग्रन्थं परमं प्रकृष्टं गुह्यं गोप्यं श्रावयेत् ग्रन्थतोऽर्थतश्च ब्राह्मणानां संसदि ब्रह्मसंसदि प्रेतः शुचिः भूत्वा श्राद्धकाले वा श्रावयेत् भुञ्जानां तत् श्राद्धम् अस्य आनन्त्याय अनन्तफलाय कल्पते समर्थ्यते। द्विवचनम् अध्याय परिसमाप्त्यर्थम् इति तृतीयवल्ली भाष्य। एवमत्र प्रथम अध्यायः समाप्तः भवति एतस्य ग्रन्थस्य। प्रथमे अध्याये आत्मनः
सम्यक् विवेचनं कृतं। रथरूपकल्पनया शरीरम् आत्मनः पृथक् इति दर्शितम्। इन्द्रियेभ्यः आरभ्य पुरुषतत्त्वं यावत् श्रेष्ठतायाः तारतम्येन, अर्थात श्रेष्ठतायाः तारतम्यं निर्दिश्य सा काष्ठा सा परा गतिः इति पुरुषतत्त्वाय उक्तम्। न ततोपि श्रेष्ठं किमपि इति तस्मात् निर्दिष्टम्। पुरुषः सः परमात्मा, तदेव तव स्वरूपम्, अर्थात तत्त्वं तवात्मा इति। सर्वव्यापकः अयं पुरुषः, एष सर्वेषु भूतेषु गूढोत्मान प्रकाशते इति निर्दिष्टः। यत्र शरीरम् इदं तत्रापि चैतन्यं वर्तते, आत्मा वर्तते, परंतु न दृश्यते इति गूढ़ार्थता तत्र निर्दिष्टा। एवं चेत तदा उच्यते दृश्यते त्वग्र्या बुद्ध्या, अर्थात तमात्मानं तदा एव द्रष्टुं शक्यते, अवगन्तुं शक्यते, यदा बुद्धिः कीदृशी भवति, अग्र्या बुद्धिः भवति। अग्र्या बुद्धिः इत्युक्ते अतिसूक्ष्मा बुद्धिः, एकाग्रतया एव एतस्य आत्मनः चिन्तनम् आरभ्यते। तस्मात् अयमहमस्मि इति बोधः भवति। इत्युक्ते सदा सर्वदा विद्यमानः अपि न दृश्यते। यथा चित्रपटः अस्ति, चित्रपटे चित्रं दृश्यते, परंतु नित्यं तत्र पटः अस्ति, परं पटं प्रति अस्माकम् अवधानं न गच्छति। संपूर्णे पटे केवलं चित्रमेव दृश्यते। हाँ, कदाचित् एवं भवितुमर्हति, पटस्य अपेक्षया चित्रं लघु अस्ति चेत् चित्रं परितः पटः अपि दृश्यते, परंतु पटं यावत् चित्रम् अस्ति चेत् चित्रमेव दृश्यते, पटः न दृश्यते। तात्पर्यं किं? पटः तत्र नास्ति इति न, अस्ति, न दृश्यते इत्यपि नास्ति, दृश्यते, परंतु तत्र कश्चन प्रतिबन्धः अस्ति, यस्मात् कारणात् तन्न दृश्यते इति तात्पर्यम्। तद्वत् एतत् सम्पूर्णं जगत्, एतस्मिन् जगति एतत् सम्पूर्णं जगत् तदेतस्मिन् परमात्मनि एव विद्यते। विद्यमानं सत् दृश्यते, परं परमात्मा न दृश्यते। परमात्मा नास्ति इति न, यतो हि अधिष्ठान चैतन्यम् एव यस्मिन् जगतः प्रतीतिः अस्ति, तस्मिन्नेव जगत्, तथापि न दृश्यते। तदत्र कश्चन प्रतिबन्धः स्यात्। अतः कश्च सः प्रतिबन्धः,
सः प्रतिबन्धः कथं ज्ञातव्यः अथवा प्रतिबन्धं ज्ञात्वा एव आत्मनः स्वरूपविषये बोधः सम्भवति। तस्य प्रतिबन्धस्य किं च तत्कारणम् इत्यपि ज्ञातव्यम्। येन स्वरूपभूतः आत्मा न दृश्यते इति। तथा च जगत् यत् वस्तुतः नास्ति तदेव दृश्यते, तस्य यत् कारणमस्ति एवं द्रष्टुम् इत्युक्ते यः प्रतिबन्धः, तत् प्रतिबन्धम् इदानीं द्वितीयस्य अध्यायस्य प्रथमवल्याः प्रथमः मन्त्रः निर्देष्टुम् आरभते। एकवारं भाष्ये संगतिं पश्यामः। एषः सर्वेषु भूतेषु गूढोत्मा न प्रकाशते। एषः सर्वेषु भूतेषु न प्रकाशते। दृश्यते त्वग्रया बुद्ध्येत्युक्तम्। दृश्यते दृश्यते त्वया बुद्ध्या कः पुनः प्रतिबन्धः। कः पुनः प्रतिबन्धः। अग्र्यायाः बुद्धेः अज्ञाय बुद्धेः येन तदभावादात् तत्तत् अभावात् येन अभावात् आत्मा न दृश्यते इति। आत्मा दृश्यते इति। तददर्शन कारण प्रदर्शनार्थ वल्यारभ्यते। विज्ञाते हि श्रेयः प्रतिबंध कारणे तदपनयनाय यत्नः आरब्धुं शक्यते नान्यथा इति। यत्नः आरब्धुं शक्यते नान्यथा इति। एष सर्वेषु भूतेषु गूढोत्मा न प्रकाशते इति। अनादि अविद्या प्रतिबंधः दर्शितः। एष सर्वेषु भूतेषु गूढोत्मा न प्रकाशते इति। तत्र तात्पर्येण किम् उक्तम्? अनादि अविद्या रूप प्रतिबंधः अस्ति, एतस्मात् कारणात् न प्रकाशते इति। एवं पूर्वं यदुक्तम् तदेव अधुना आगन्तुक प्रतिबंध दर्शनाय, प्रतिबंधं दर्शयितुम् एषा वल्ली अस्ति इति तात्पर्यम्। इति सम्बन्धम् अत्र एतेन वाक्येन दर्शयति भगवान् भाष्यकारः। एष सर्वेषु भूतेषु गूढोत्मा न प्रकाशते परं दृश्यते तु। यद्यपि न प्रकाशते परं दृश्यते। कथं दृश्यते? अग्र्या बुद्ध्या दृश्यते इति उक्तम्। अर्थात् सदा सर्वदा न प्रकाशते चेत् तत्र नास्ति इति अर्थः भवति। परन्तु दृश्यते तु इति कथनेन पक्षान्तरे यदा दृश्यते इति वदति तदा तस्य तात्पर्यं किं भवति? अत्र न प्रकाशनाय अदर्शनाय निश्चयेन किंचित् कारणं वर्तते, अर्थात् कश्चन प्रतिबन्धः अस्ति इति। कः पुनः प्रतिबन्धः? सः प्रतिबन्धः कः अस्ति? येन अग्र्यायाः बुद्धेः
अर्थात यदा बुद्धिः एकाग्र्या भवति, एकम अग्र्यम अथवा अग्रे यस्याह बुद्धेः, एकम इत्युक्ते किम्? एकमेव प्रत्यगात्मा तत्त्वं, प्रत्यगात्मानम् इति एकमेव तत्त्वं यदा अग्रे भवति तदा तेन एकाग्र्येण, अर्थात येन, येन किं भवति? येन तद अभावात्, तत् अभावात्, तस्य अभावः तद अभावः, तस्य अभावः इत्युक्ते तस्य प्रतिबन्धस्य अभावः। सः प्रतिबन्धः यदा दूरं भवति तदा तस्मात् इत्युक्ते बुद्धिः यदा एकाग्र्या भवति, एकाग्रोत्पत्तिं प्राप्य, एकाग्र्यं प्राप्य इत्युक्ते बुद्धौ यदा एकाग्रता उत्पद्यते तदा सा एव बुद्धिः तं प्रतिबन्धं दूरं करोति इति तात्पर्यम्। यदा प्रतिबन्धः न भवति, तस्य प्रतिबन्धस्य अभावः भवति, तदा तद अभावात् इत्युक्ते प्रतिबन्धः अस्ति तस्मात् आत्मा न दृश्यते। यदा तस्य अभावः भवति, प्रतिबन्धः नास्ति, तदा तु तस्य आत्मनः दर्शनं भवितुं शक्यते। अतः आत्मा तस्य तत् अदर्शन कारण प्रदर्शनार्थ इत्युक्ते तस्य आत्मनः अदर्शनस्य यत् कारणमस्ति तत् कारणं निर्देष्टुं, दर्शयितुं, तस्य आत्मनः अदर्शनस्य कारणं प्रतिबन्धः। अतः प्रतिबन्धं निर्देष्टुं प्रदर्शनार्था, वल्ली स्त्रीलिंगे अस्ति, अतः प्रदर्शनार्था इति विशेषणं। प्रदर्शनार्था इयं वल्ली आरभ्यते इत्यर्थः। विज्ञाते हि श्रेय प्रतिबंध कारणे, श्रेयसः प्रतिबंधः श्रेयः प्रतिबंधः। श्रेयः इत्युक्ते मोक्ष प्रयोजनं, मोक्ष प्रयोजनस्य अर्थात परम पुरुषार्थस्य कृते प्रतिबंधः यः अस्ति सः प्रतिबंधः विज्ञातश्चेत्, ज्ञातः चेत् तस्मिन् ज्ञाते तत् अपनयनाय, तस्य प्रतिबंधस्य दूरीकरणाय, प्रतिबंधं दूरीकर्तुम्, अपनेतुं यत्नः आरब्धुं शक्यते। तदा वयं प्रयत्नं कर्तुं शक्नुमः, न अन्यथा। प्रतिबंधः न ज्ञातः चेत् कथं प्रयत्नं कुर्मः? रोगः अस्ति, रोगस्य निदानं प्राप्तं चेत् औषधिः सम्भवति। निदानमेव न ज्ञातं, निदानम् इत्युक्ते तस्य कारणमेव न ज्ञातं, रोगस्य मूलं किमस्ति इति न ज्ञातं चेत् किमपि कर्तुं न शक्यते इति तात्पर्यं भवति। अतः एतदर्थं मन्त्रस्य आरम्भः। मन्त्रं पठामः। पराञ्चिखानि व्यतृणत् स्वयंभूः, पराञ्चिखानि पराञ्चिखानि व्यतृणत् स्वयंभूः, पराचिखानि व्यतृणत् तस्मात् परां पश्यति नान्तरात्मन्, कश्चित् धीरः प्रत्यगात्मानमैक्षत्, आवृत्तचक्षुरमृतत्वं
त्वमिच्छन् आवृतचक्षुरं तत्त्वमिच्छन् पराञ्चिकानि पराञ्चिकानि स्वयं तस्मात् तस्मात् परां परां पश्यन्नाथ पश्यति नान्तरात्मन् कश्चिदेतद्दर्शति आवृत्तचक्षुरमृतत्वमिच्छन् परांचि खानि व्यतृणत् स्वयं भूः तस्मात् परां पश्यति न अंतरात्मन् कश्चित् धीरः प्रत्यगात्मानम् ऐक्षत आवृत्तचक्षुः अमृतत्वम् इच्छन् इति पदच्छेदः। स्वयंभूः खानि परांचि व्यतृणत् तस्मात् परां पश्यति न अंतरात्मन् कश्चित् तस्मात् परम् आवृत्तचक्षुः कश्चित् धीरः अमृतत्वम् इच्छन् प्रत्यगात्मानम् ऐक्षत इति अन्वयः। स्वयंभूः स्वयंभूः अर्थात परमेश्वरः प्रजापिता ब्रह्म सृष्टिकर्ता इत्यर्थः। येन सूक्ष्म ब्रह्मांडस्य इत्युक्ते सूक्ष्म पंचभूतानां स्थूल पंचभूतानां तैः पंचभूतैः इंद्रियादीनां निर्माणं कृतम्। अतः निर्माता कः अस्ति? मायोपाधि परमेश्वरादेव सर्वम् आगतं खलु। अतः सः परमेश्वरः एव निर्माता। साक्षात् कः परमेश्वरः इति पृष्टे सति सृष्टिकर्ता। सृष्टिकर्ता कः इति ब्रह्मा प्रजापति। अतः सः परमेश्वरः इति स्वयंभूः। स्वयंभूः अर्थात परमेश्वरः ब्रह्मा इत्यर्थः। खानि खानि इत्युक्ते इन्द्रियाणि। इन्द्रियाणां कृते खानि इति उच्यते। परांचि परांचि परात् अंचन्ति गच्छन्ति इति परांचि अर्थात स्वभावतः येषां गमनं परं प्रति बहिः इति एतया दृष्ट्या। इत्युक्ते एकेन पदेन किं वक्तुं शक्नुमः? बहिर्गमनशीलानि इन्द्रियाणां कृते उच्यते बहिर्मुखानि इत्यर्थः। परांचि अर्थात बहिर्मुखानि बहिर्गमनशीलानि। व्यतृणत् व्यतृणत् अर्थात हिंसितवान्। अहिंसत् इति वक्तुं शक्यते हिंसितवान्। तस्मात् तस्मात् अर्थात तस्मात् कारणात्। तस्मात् कारणात् अर्थात हिंसनात् हिंसितवान् एतस्मात् कारणात्। परांग परांग इत्युक्ते पराक रूपान्। पश्यति पश्यति अर्थात
उपलभते न अंतरात्मन। न अंतरात्मन अर्थात न अंतरात्मानम। आवृत्त चक्षुः। आवृत्त चक्षु इत्युक्ते व्यावृत्त चक्षुः, प्रतिनिवृत्त चक्षुः, कश्चित् धीरः, कश्चन विवेकी। अमृतत्वम। अमृतत्वम अर्थात अमरण धर्मत्वम इत्युक्ते नित्य स्वभावता, नित्य स्वभावताम्। तत्र द्वितीयान्तम् अस्ति, अतः नित्य स्वभावताम् इति। इच्छन्। इच्छन् इत्युक्ते अभिलषन्, प्राप्त्येच्छया, प्राप्तं कर्तुमिच्छति, तस्मात् अभिलषन्। प्रत्यगात्मानम्। प्रत्यगात्मानम् अर्थात स्वं, स्वात्मानम्, अमरण धर्माणम् इत्यर्थः। ऐक्षत। ऐक्षत इत्युक्ते इच्छति इत्यर्थः। वेदेषु काल नियमः न भवति क्रियापदेषु, अतः तस्य तस्य क्रियापदस्य प्रकरण अनुसारं, विवक्षा अनुसारम् अर्थः करणीयः भवति। अतः ऐक्षत इत्युक्ते इच्छति इति। एवं प्रतिपदम् अर्थं पश्यामः चेत् सामान्यः अर्थः कः इत्युक्ते स्वयंभूः परमात्मा ब्रह्मा एतानि यानि इन्द्रियाणि सन्ति तानि स्वाभाविकतया कीदृशानि रचितानि, बहिर्मुखानि रचितानि। वस्तुतः बहिर्मुखानि कृत्वा इन्द्रियाणि, इन्द्रियाणां कृते एषा या बहिर्मुखता परमेश्वरेण प्रदत्ता, तस्मात् परमेश्वरः इन्द्रियाणां प्रति किं कृतवान्, हिंसां कृतवान्। किमर्थम्? एतानि यानि इन्द्रियाणि इत्युक्ते एतेषां सर्वेषां यत् मूलकारणम् अस्ति तत् मूलकारणम् आत्मा, एतस्मात् कारणात् एव अवगन्तुं न शक्यते। यतोहि एतानि इन्द्रियाणि बहिर्मुखानि भवन्ति, बाह्यविषयान् प्रति गच्छन्ति, अतः सदा सर्वदा दृष्टौ किं भवति, बाह्यमेव सर्वम् इति कृत्वा वस्तुतः ब्रह्मा किं कृतवान्, हिंसां कृतवान् इति व्यतृणत्। एतदेव कारणम् अत्र भवति। किं किं कारण, किमर्थं भवति, किं तद्, एतस्मात् कारणात् एव प्रत्येकमपि मनुष्यः, यतोहि इन्द्रियाणि सदा सर्वदा बहिर्गच्छन्ति, अतः आत्मानं प्रति कस्यापि दृष्टिः न भवति। कुत्र दृष्टिः भवति, पराक् दृष्टिः भवति, बहिः एव भवति। तो परां एव पश्यति, न अंतरात्मानं पश्यति इत्यर्थः। यतोहि बुद्धेः एकाग्रता अपेक्षते। विषयान् प्रति बुद्धि भवति चेत् अन्यूनं पञ्चविषयाः। अन्यूनं पञ्चविषय इत्युक्ते इन्द्रियम् अधिकृत्य विषयं पश्यामः चेत् पञ्चज्ञानेन्द्रियाणि चेत् पञ्चविध विषयाः। पुनः एकैकविध विषये अनेके विषयाः सन्ति, बहवः विषयाः सन्ति।
अतः बुद्धिः एकं विषयं स्वीकृत्य तिष्ठति चेत् एकाग्र्या वर्तते इति वक्तुं शक्यते। विषयेषु बहवः विषयाः सन्ति, अतः बुद्धिः कुत्र वर्तते? बहुषु विषयेषु। तेषु बहुषु विषयेषु बाह्यम् इत्येव अर्थः भवति। अहं प्रत्यगात्मा इति एतद् यत् तं प्रत्यगात्मानं द्रष्टुं चेत् बुद्धेः दिक् परिवर्तनम् आवश्यकं भवति। या बुद्धिः बहिः गच्छन्ती अस्ति सा बुद्धिः अन्तः भवेत् खलु, अन्तरात्मानं प्रति गच्छेत्। अतः बुद्धेः वैपरीत्यं भवति एतस्मात् कारणात्। परन्तु कश्चित् धीरः विवेकी कीदृशः? आवृत्तचक्षुः। यः चक्षु इति उपलक्षणम् इन्द्रियाणां, यः इन्द्रियाणां सम्यक् निग्रहं कृतवान्। इत्युक्ते इच्छति चेतेव इन्द्रियाणि बहिः गन्तुं शक्नुवन्ति, अन्यथा तत्तत् तत्रैव तिष्ठन्ति इत्यर्थः। एवं कश्चन आवृत्तचक्षुः धीरः विवेकी अमृतत्वम् इच्छन्। इत्युक्ते स्वात्मनः स्वरूपम् अवबोद्धुम् इच्छति। एतस्मात् कारणात् सः किं करोति? प्रत्यगात्मानम् ऐक्षत्। तदा सः प्रत्यगात्मानम् एव इच्छति। प्रत्यगात्मानम् अवगच्छति चेत् अमरणतत्त्वं स्वस्य स्वरूपम् अवगन्तुं शक्नोति। अतः इति अर्थः। भाष्यं पश्यामः। परांचि परागच्छन्ति परांचि परांसि परां गच्छन्ति इति खानि पुनः एकवारं वदामि। परांचि परांचि पराक् अंचन्ति गच्छन्ति इति। गच्छन्ति गच्छन्तीति खानि तदुपलक्षितानि खानि तदुपलक्षितानि श्रोत्रादीनि इन्द्रियाणि खानि इति उच्यन्ते। श्रोत्रादीनि इन्द्रियाणि खानि उच्यन्ते तानि परांचि एव तानि परांचि एव शब्दादि विषय प्रकाशनाय प्रवर्तन्ते। विषयप्रकाशनाय प्रवर्तन्ते यस्मात् एवं स्वाभाविकानि तानि यस्माद् एवं स्वाभाविकानि तानि व्यजनद्धिर हिंसितवान् हननं कृतवान् इत्यर्थः। हननं कृतवान् इत्यर्थः। परांचि परांचि इति प्रतीकं मंत्रस्य शब्दः। परांचि इति पदं स्वीकृत्य व्याख्यानं करोति। परांचि इति परात् अंचन्ति गच्छन्ति इति परांचि। पराक् अंचन्ति परांचि शब्दस्य अंचन्ति इत्युक्ते किम्? अंचन्ति इत्युक्ते गच्छन्ति। अतः परांचिति उच्यते। कानि तानि गच्छन्ति इति। खानि खानि इत्युक्ते किम्? तदुपलक्षितानि इत्युक्ते अत्र गमनम् उपलक्ष्य
विषयान् प्राप्तुं येषां गमनं भवति तानि इन्द्रियाणि इति। अतः श्रोत्रादीनि इन्द्रियाणि खानि इति उच्यन्ते इति अर्थः। तानि परांचि एव शब्दादि विषय प्रकाशनाय प्रवर्तन्ते। एतानि यानि इन्द्रियाणि सन्ति एतेषाम् इन्द्रियाणां कार्यं किम्? स्वस्व विषय स्वस्व अर्थात स्वेन्द्रिय संबद्ध ये विषयाः सन्ति तेषां विषयाणां ज्ञानं प्रकाशनं बोधः। यथा चक्षुरिन्द्रियमस्ति, चक्षुरिन्द्रियस्य विषयः कः? रूपदर्शनं, रूपबोधः। अतः शब्द स्पर्श रूप रस गन्धाः एते ये विषयाः सन्ति एतान् विषयान् अवबोधयितुं प्रकाशयितुं पृथक् पृथक् इन्द्रियाणि सन्ति। यथा शब्दं प्रकाशयितुं श्रोत्रेन्द्रियमस्ति, रूपं प्रकाशयितुं चक्षुरिन्द्रियमस्ति, स्पर्शं प्रकाशयितुं त्वगिन्द्रियमस्ति, रसं प्रकाशयितुं रसनेन्द्रियमस्ति, गन्धं प्रकाशयितुं किमिन्द्रियम्? घ्राणेन्द्रियम्। घ्राणेन्द्रियम्। अतः विषये एव सर्वे सन्ति खलु। घ्राणेन्द्रियमस्ति इत्युक्ते सर्वे विषयाः पञ्चकूटौ आगच्छन्ति। रूपभेदः भवितुमर्हति इत्युक्ते वर्णः आकारः इति विविधता भवितुमर्हति वर्णस्य आकारस्य, परन्तु सर्वेषां वर्णानाम् आकाराणां ग्रहणं चक्षुरिन्द्रिय द्वारा भवति। चक्षुरिन्द्रियस्य अपि अत्र एकं वैशिष्ट्यमस्ति। तस्य वैशिष्ट्यमस्ति रूपं। रूपम् इत्युक्ते वर्णः इत्यादिकं तेषु आकारबोधः त्वगिन्द्रिय द्वारा अपि भवितुमर्हति। वस्तु हस्ते स्वीकुर्मः, हस्ते स्वीकृतं वस्तु चतुष्कोणाकारः वा गोलाकारः वा इति त्वगिन्द्रिय द्वारा अवगन्तुं शक्यते खलु। परन्तु कः वर्णः इति त्वगिन्द्रिय द्वारा अवगन्तुं न शक्यते। तदर्थं चक्षुरिन्द्रियस्य अपूर्वता अस्ति। एवमेव सर्वेषाम् इन्द्रियाणाम् अपूर्वता तत्तत् स्वविषये भवति। यथा गन्धग्रहणं केवलं घ्राणेन्द्रिय द्वारा शक्यते, त्वगिन्द्रिय द्वारा न शक्यते, चक्षुरिन्द्रिय द्वारा अपि न शक्यते। यथा इदं पाटलपुष्पं, पाटल सुगन्धः अस्ति, चक्षुरिन्द्रिय द्वारा गन्धं ग्रहीतुं न शक्यते, घ्राणेन्द्रिय द्वारा एव शक्यते। एतेषां सर्वेषाम् इन्द्रियाणां स्वस्वविषये अपूर्वता अस्ति। पुनः एतेषां सर्वेषाम् उत्पत्तिक्रमेण यदि पश्यामः तर्हि आकाशात् वायुः, वायोः अग्निः। अतः आकाशस्य गुणः वायु तत्वे भविष्यति। आकाशस्य स्वस्य
वायोः च इति द्वयं मिलित्वा एतस्मिन् तत्त्वे तथैव यथा यथा अधस्तन तत्त्वं प्रति गच्छामः तथा तथा तेषां ते गुणाः तत्र तत्र भविष्यन्ति इति गुणदृष्ट्या तस्मात् तेषां बोधः अपि भवति। परन्तु यस्य इन्द्रियस्य अपूर्वता अस्ति तत्तु तस्मिन्नेव स्थास्यति इत्यर्थः। एवम् एतानि सर्वाणि इन्द्रियाणि एतानि परांचि किं कुर्वन्ति? शब्दादि विषय प्रकाशनाय प्रवर्तन्ते। शब्दादि आदिपदेन शब्द आदिपदेन किं गृह्यते? घ्राण रूपग्रन्थ सर्वेपि विषयाः तेषां प्रकाशनाय प्रवर्तन्ते। यस्मात् एवं स्वाभाविकानि एतानि इन्द्रियाणि कीदृशानि सन्ति? एतेषाम् इन्द्रियाणां कार्यं किमस्ति? सर्वविषयाणां प्रकाशनम् अर्थात् अवबोधः ज्ञानम्। अतः तदर्थमेव स्वाभाविकानि एतानि तानि इन्द्रियाणि स्वाभाविकानि सन्ति, स्वाभाविकतया प्रवृत्तिः अस्ति। परन्तु एतानि तानि व्यतृणत् इत्युक्ते हिंसितवान् हननं कृतवान् इति। कः असौ? कः असौ स्वयंभूः परमेश्वरः स्वयं परमेश्वरः स्वयमेव स्वतन्त्रः भवति सर्वदा स्वतन्त्रः भवति सर्वदा न परतन्त्रः इति। न परतन्त्रः इति। तस्मात् परां पराग्रूपान् तस्मात् परारूपान् अनात्मभूतान् शब्दादीन् पश्यति उपलभते उपलब्धा न अंतरात्मन् न अंतरात्मानम् इत्यर्थः। कः असौ एतानि इन्द्रियाणि व्यतृणत् सः कः? असौ सः कः? कः अयम् इति। स्वयंभूः स्वयंभूः अर्थात् परमेश्वरः स्वयमेव जातः इति स्वयंभूः इत्युक्ते यस्य उत्पत्ति निमित्तम् अन्यत् किमपि कारणं नापेक्षितम् सः स्वयंभूः। स्वयंभूः अर्थात प्रजापति ब्रह्मा। यथा सर्वेषां जीवानाम् उत्पत्त्यर्थं गर्भधारणम् आवश्यकम् अथवा यदि जरायुश्चेत गर्भधारणम्, अंडजश्चेत अंडे गर्भः, स्वेदजश्चेत जले स्वेदे तत्र तस्य उत्पत्तिः, उद्भिजश्चेत पृथिव्यां तत्र इत्युक्ते उत्पत्ति निमित्तम् एतत् किमपि कारणम् अपेक्षते। परन्तु परमेश्वरः ब्रह्मा प्रजापिता तस्य कृते एतत् एकमपि कारणं नापेक्षितं भवति। अतः उच्यते स्वयंभूः स्वयं जातः इति। यथा बहूनि
स्वयंभू शिवलिंगानि सन्ति, मंदिराणि सन्ति। यतोहि केनचित् निर्मितम् इति तत्र न निर्दिश्यते, नास्ति किमपि तादृशम् अन्यत् प्रमाणम्। अतः स्वयंभूः इति उच्यते। एवं स्वयंभूः परमेश्वरः इत्युक्ते किं? स्वयमेव, अर्थात सः स्वयं स्वतन्त्रः भवति। तस्य सर्वं तन्त्रं स्वीयमेव भवति। स्वयमेव स्वस्य तन्त्रः, तस्य कृते अन्यस्य तन्त्रस्य अपेक्षा न भवति। अतः स्वतन्त्रः। कदा एवं? सर्वदा। इत्युक्ते न कदापि पारतन्त्र्यं न परतन्त्रता इति। तस्मात् परां, इदानीं तस्मात् परां पश्यति इति एषा व्याख्या कस्य आसीत्? स्वयंभू इति पदस्य। इदानीं तस्मात् परां पश्यति इति पदानां व्याख्यां करोति। तस्मात्, तस्मात् अर्थात् परां इत्युक्ते पराग रूपान्, रूपान् इत्युक्ते विषयान्। ते के विषयाः? आत्मानं विहाय यत् किमपि पश्यामः तत् किम्? अनात्मा। एतत् सम्पूर्णं दृश्यम् अनात्मा। ब्रह्मांडं सम्पूर्णम् अनात्मा। तस्मिन् आत्मनि दृश्यमानम् एतत् सर्वम्। आत्मानं विना यद्यपि न संभवति, तस्मिन् आत्मनि एव। अतः आधारः अधिष्ठानम् आत्मा एव। अतः एतस्मिन् आत्मनि एव दृश्यमानम् एतत् सम्पूर्णमपि यद् अस्ति वास्तविकतया किमस्ति? अनात्मा एव अस्ति। अतः यं कमपि विषयं पश्यामः सः विषयः अनात्मा एव। एतस्मात् रूपान् इत्युक्ते अनात्मा यदस्ति तान् भूतान्, अनात्मभूतान्, अनात्मस्वरूपान्, अनात्मभूतान्। अनात्मभूतान् इति पद इति कथनेन अनात्मस्वरूपं यदस्ति तद्, पुनः भौतिकं यदस्ति तत्सर्वं। सर्वेपि विषयाः भौतिकाः एव, भूतभौतिकाः। अतः भौतिकान् तान् एते एकैकं पदं स्वीकृत्य पश्यामः चेत् शब्दादीन्, अर्थात शब्द स्पर्श रूप रस गंधादयः, एते सर्वे विषयाः। एतान् विषयान् पश्यति। पश्यति इत्युक्ते उपलभते। कः? उपलब्धा। उपलब्धा इत्युक्ते प्रत्येकमपि जीवः, मनुष्यः सः उपलभते। इत्युक्ते यः विषयान् भुङ्क्ते, भोक्ता, अर्थात उपाधिम् अधिकृत्य सर्वः अपि जीवः इत्यर्थः। एवं जीवः किं न उपलभते? तत्र वस्तुद्वयमपि अस्ति खलु। यं रूपं पश्यामः तत्र एव चैतन्यं परमात्मा अपि वर्तते खलु। परमात्मा एव अधिष्ठानम्। अधिष्ठानं विना न किमपि तत्र संभवति। यस्मिन् अधिष्ठाने इत्युक्ते यथा वयं पिक्चर पश्यामः, चित्रं पश्यामः, तदा तच्चित्रं यस्यां यवनिकायाम् अस्ति, यस्मिन् पटे अस्ति, तत् पटं वयं न पश्यामः, केवलं चित्रमेव पश्यामः। तथैव यदा विषयग्रहणं क्रियते तदा ते विषयाः
कुत्र सन्ति अधिष्ठान चैतन्ये परम अधिष्ठान चैतन्यं तु न गृह्यते केवलं विषय एव गृह्यते अतः विषयान् पश्यन्ति परन्तु अंतरात्मा यदस्ति आत्मानम् अंतरात्मानं न पश्यन्ति इत्यर्थः। यद्यपि बाह्य दृष्ट्या अपि परमात्मानं अवगन्तुं शक्नुमः परन्तु तत्रापि अवगमनं न भवति यतो हि आदौ आन्तरदृष्टिः आवश्यकी अस्ति। यावत् कालपर्यन्तम् अंतरात्मानं प्रति प्रत्यगात्मानं प्रति दृष्टिः न भवति बुद्धिः न भवति अहं कः इति बोधः न भवति तावत् कालपर्यन्तम् अहं सर्वव्यापकः इति बोधः अपि न भवति तावत् कालं बहिः दृश्यमानं यत् किमपि अस्ति तस्यापि बोधः न संभवति। ईशावास्यमिदं सर्वं यदा उच्यते तदा जगति विद्यमानं सर्वं यत् किमपि अस्ति तत् परमात्मा मात्रमेव अस्ति इति दृष्टिः परन्तु इयं दृष्टिः तदा एव संभवति यदा अहम् इति बोधः भवति तदा। अतः एषः अंशः अस्माभिः तत्र अवधातव्यः भवति। एवम् अयम् उपलब्धा किम् उपलभते भूतादि भौतिकानि सर्वाणि सर्वान् अपि शब्दादीनि विषयान् उपलभते परन्तु अंतरात्मानं न उपलभते इत्यर्थः। एवं स्वभावेऽपि सति लोकस्य कश्चित् कश्चित् नद्याः प्रतिस्रोतः प्रवर्तनमिव धीरः धीमान् विवेकी प्रत्यगात्मानं प्रत्यक् असौ आत्मा च इति प्रत्यगात्मा आत्मानं प्रत्यक् चासौ आत्मा चेति प्रत्यगात्मा प्रत्यगात्मा प्रतीचि एव आत्मशब्दः रूढः लोके नान्यस्मिन् प्रतीचिः एव अन्यस्मिन् एवं स्वभावे अपि सति लोकस्य अर्थात सर्वस्य अपि लोकस्य यद्यपि एवं स्वभावः अस्ति कः स्वभावः इन्द्रियाणां बहिर्गमनम् इति एवं अस्ति चेत् तथापि तत् स्वभावे सति अपि कश्चित् अर्थात लोके विद्यमानेषु कश्चन तादृशः भवति कीदृशः भवति यः नद्याः प्रतिस्रोतः प्रवर्तनमिव इत्युक्ते नदी प्रवहति नद्याः प्रवाहः अस्ति प्रवाह दिशि तरणं सरलं प्रायः सर्वेपि तथैव कुर्वन्ति यत् सरलं तत् कुर्वन्ति अर्थात प्रवाह यथा नद्याः प्रवाहः अस्ति प्रवाहम् अधिकृत्य नावं चालयति नौकां चालयति गच्छति तत् विपरीतम् इत्युक्ते नद्याः स्रोत प्रवर्तनमिव नद्याः धारां कश्चन प्रवर्तेत तद् विपरीतं कश्चन यः कर्तुं प्रयतते सः एव धीरः इति उच्यते तादृशः कश्चन सर्वसामान्यः कः
यह स्वाभाविकतया प्रवहति, तेषु कश्चन यः विशिष्टः अस्ति, धीरः अस्ति, यः नद्याः प्रवाहं परिवर्तयति, तादृशः कश्चन प्रवर्तनमिव यः कश्चन धीरः अस्ति, धीमान् विवेकी, सः किं करोति? एतानि इन्द्रियाणि एतेषां बहिर्गमनं निरोधयति। इत्युक्ते मनः बुद्धिं च स्थगयति। स्थगयित्वा किं करणीयं? दिशा दातव्या। नदी अस्ति, नद्याः प्रवाहम् अवरोधयति चेत् दिशा दातव्या, अन्यथा पृष्ठतः सर्वं जलप्लावं भविष्यति, प्लवयति। तथैव इन्द्रियाणि एकवारम् अवरुद्धानि चेत् पुनः मनः बुद्धिः एतद् यदस्ति तद् मनसः बुद्धेः गमनम् इन्द्रियैः सह आसीत्, इदानीं गमनं नास्ति। गमनं नास्ति चेत् किमपि गमनं दातव्यम्, अन्यथा निद्रा भविष्यति। निद्रा चेदपि आत्मावबोधः नास्त्येव। अतः आत्मावबोधाय प्रत्यगात्मानं प्रति परिवर्तनं, तत् तत् अर्थात तद्दिशि गमनम् इत्यर्थः। एवं कश्चन धीमान् विवेकी किं करोति? प्रत्यगात्मानं प्रति। प्रत्यगात्मा इत्युक्ते किं? प्रत्यक्षासौ आत्मा प्रत्यगात्मा, प्रत्यक्ष असौ आत्मा इति प्रत्यगात्मा विग्रहः। इत्युक्ते असौ आत्मा प्रत्यक् इति। प्रत्यक् इति कथनस्य तात्पर्यं किमस्ति? प्रतीचि एव आत्मशब्दः रूढः लोके। अयम् आत्मशब्दः प्रतीचि एव लोकः रूढः, न तु पराञ्चि। पराञ्चि आत्मशब्दः न सिद्धः, प्रतीचि एव। कश्चन यदि वदति आत्मा मम आत्मा, यदा मम आत्मा इत्युक्ते वदति तदा देहं निर्दिश्य अहम् इति वदति। अहम् अहम् अहं वद चेत् अहम् इति वदति कोऽपि, अन्यं निर्दिशति अनन्तरम् अहम् इति वदति नैव। अहम् इति वदति चेत् स्वात्मानमेव, इत्युक्ते पराञ्चि बहिः निर्दिशति चेत् परं परागमनम् अन्तः अत्र एतस्मिन् दिशि एतस्यां दिशि निर्दिशति चेत् तदेव अस्ति प्रत्यक्। अतः पराक् प्रत्यक् इति द्वयोः शब्दयोः अर्थः सम्यक् बोधव्यः। एतदर्थम् अत्र उक्तं। किमुक्तं? प्रतीचि एव आत्मशब्दः रूढः लोके। लोके संसारे जगति आत्मा, आत्मशब्दः इत्युक्ते आत्मा प्रतीचि एव रूढः प्रसिद्धः, न अन्यस्मिन्। अन्यस्मिन् अर्थे आत्मशब्दस्य प्रसिद्धिः नास्ति इति। व्युत्पत्तिपक्षेपि तत्र एव आत्मशब्दः वर्तते। यच्चाप्नोति यदा दत्ते यच्चात्ति विषयानिह यच्चास्य संततो भावः तस्मात् आत्मेति कीर्त्यते।
तस्मात् आत्मा इति कीर्त्यते, अर्थात किम कथम आत्मा इति उच्यते, आत्मा इति पदस्य कः अर्थः इति एतदर्थम् अयं श्लोकः अस्ति भगवता भाष्यकारेण भाष्ये व्याख्यायामेव उक्तः श्लोकः। अनन्तरं पश्यामः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ श्री गुरुभ्यो नमः। हरिः ॐ। धन्यवादः। धन्यवादः स्वामी। धन्यवादः स्वामिन् प्रणमामि। स्वामिनः धन्यवादः स्वामीजी। शुभरात्रिः। ओम धन्यवादः स्वामी। ओम धन्यवादः स्वामिन् नमामि। ओम नारायण। धन्यवादः स्वामीजी। लघु संशयः वर्तते मम। आं भगिनी। स्वयंभूः इत्युक्ते शिवः इति स्वीकरणीयं वा परमेश्वरः इति अथवा ब्रह्मा इति वा? अत्र सृष्टिकर्ता ब्रह्मा एवम् अत्र किञ्चित् मम भ्रमः वर्तते। स्वयंभूः इति परमेश्वरः इति स्पष्टम्। परमेश्वरेषु कः परमेश्वरः स्वीकरणीयः तर्हि अत्र इन्द्रियादीनाम् इन्द्रियाणि व्यतृणत् इति वदामः चेत् इन्द्रियाणि हिंसितानि, अर्थात इन्द्रियाणाम् उपरि हिंसा कृता। व्यतृणत् अस्ति, अत्र वि अतृणत् व्यतृणत्। व्यतृणत् इति शब्दस्य पदच्छेदं कुर्मः चेत् वि अतृणत् व्यतृणत्। त्रिय हिंसायां, त्रिय हिंसा अनादरयोः, हिंसा च अनादर अनादरश्च इत्यनयोः अर्थे त्रिय धातु अस्ति, अतः तत्र व्यतृणत् इति पदमभवत्। एवं इन्द्रियाणि व्यतृणत् चेत् कः? इन्द्रियाणां निर्माता सृष्टिकर्ता। एवं चेत् कः अर्थः स्वीकरणीयः? ब्रह्मा। परमेश्वरः एव अस्ति, परमेश्वरः ब्रह्मा अथवा ब्रह्मा अपि इति उत्पत्ति दृष्ट्या यदा अवलोक्यते तदा तस्यापि मूलं यदि पश्यामः चेत् परमात्मा एव। परमात्मा एव ब्रह्मा रूपेण जातः। निर्गुण निराकार परमात्मा एव सगुण साकार रूपेण भवति, तदपि अस्माभिः अवबुध्यते। अतः कस्मिन् सन्दर्भे स्वयंभू पदस्य उपयोगः अस्ति सः सन्दर्भः द्रष्टव्यः। अस्तु, स्वामीजी, अत्र आरम्भे गूढोत्मा इति पदम् अस्ति, तत् सन्धि कृतं वा स्वामीजी? तत्र गूढः गूढः आत्मा, गूढः आत्मा इति गूढोत्मा। अस्तु, गूढः। धन्यवादः। तत्र अवग्रह प्राप्यते। अवग्रह इत्युक्ते सन्धिं निर्देष्टुमेव। गूढोत्मा, गूढः आत्मा, गूढोत्मा। मम पुस्तके अवग्रहचिह्नं नास्ति पदे। एवं वा? विसर्गस्य उकारादेशः प्राप्य एवं सन्धिविषयः अस्ति, सन्धिं पश्यन्तु। यदि न प्राप्यते तदा किन्तु वैयाकरणं स्पृशन्तु। न कथंचित् अपि न ज्ञातश्चेत् मां पृच्छ। धन्यवादः स्वामीजी। अस्तु, तर्हि मिलामः। शुभदिनम्। धन्यवादः। ओम ओम ओम। अग्रे मिलामः। नमस्कारः स्वामीजी, शुभदिनम्। ओम ओम।